नाभ्या आसीदन्तरिक्षं शीर्ष्णोद्यौत्समवर्तत पद्भ्यां भूमिर्दिशस्तोत्रात् तथा लोकागुम्मकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वापि वदन् यदास्ते धाता पुरस्ताद्यमुदा जहर शक्रप्रविद्वान् प्रतिशतसहस्रः त्वमेवं विद्वान् अमृतैः भवति नान्यपन्था विद्यते जनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिं मरीचीनां पदमिच्छन्ति वेदसः यो देवेभ्य आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मणे रुचं ब्राह्मणं जनेन्तः देवा अग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वसे रीष्यते लक्ष्मीश्च पत्न्यो अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्यात्तम् इष्टं मनिषान अमुं मनिषान सर्वं मनिषान तच्छञ्जोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपते दैवी स्वस्तिरस्तु दैवी स्वस्तिरस्तुनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जिगातु भेषजं षण्णो अस्तुपदे शञ्चतुष्पदे सम्राजं च श्रियमेवावरुन्धे शीते वाते पुण्यदेत्याः क्षेमो वै राष्ट्रस्य क्षेमो वै राष्ट्रस्य शीतो वातः क्षेमेवावरुन्धे చూశాను దూరం చేస్తాను మీరు వెళ్ళండి అనంత అలా వస్తుంది Excuse me, come back. Sir, 1 second, sir. हरि ओं शन्नो मित्रशं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम् ॐ शान्तिः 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 तच्छञ्जोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपते दैवी स्वस्तिरस्तुनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जिगातु भेषजं षण्णो अस्तु द्विपदे शञ्चतुष्पदे सहस्रशीरुषा पुरुषः सहस्राक्षसहस्रपात् स्वभूमिं विश्वतो वृत्वा अत्यतिष्ठद्दशाङ्गुलं पुरुष एवेदं सर्वं यद्भूतं यच्च भव्यम् उतामृतत्वशेषानः यदन्नेनातिरोहति एतावानस्य महिमा अतोऽध्यायागुश्च पुरुषः पादोश्च विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्धोदयित्पुरुषः पादोऽस्येह भवात् पुनः ततो विश्वं विक्रामतु शासनानशने अभि तस्माद्विराट जायत विराजो अधिपूरुषः स जातोऽच्चरिच्यत पश्चाद्भूमिमतो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वता वसन्तो अस्यासीदाज्यं ग्रीष्म इद्मश्चरद्दविः सप्तास्यासन् परिदयः त्रिसप्तसमिधः कृताः देवा यद्यज्ञन्तनुवानाः अबध्नन् पुरुषं पशुं तं यज्ञं बर्हिषि प्रौक्षन्नो
पुरुषं जातमग्रतः तेन देवा अयजन्त साध्या ऋषयश्चये तस्माज्जज्ञात् सरोतः ऋचः सामानि जज्ञिरे छन्दागुंसि जज्ञिरे तस्मात् यजुस्तस्मादजायत तस्मादस्वा अजायन्त एके चोभयादतः गावो जज्ञिरे तस्मात् जाता अजावयः यत्पुरुषं विदधुः कतिदा व्यकल्पयन् मुखं किमश्यको बाहु कावूरूपादा उच्येते ब्राह्मणो शमुखमासीत् बाहुराजन्यकृतः ऊरू तदस्यद्वैश्यः पद्भ्यागं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो जायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षं शीर्ष्णोज्जौत्समवर्तत पद्भ्यां भूमिर्दिशस्तोत्र आतु